श्री हरये नमः। कल्यतामम कुरुष्वतावतीं कल्यते भवदुपासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टयाशु तव तुष्टिमाप्नुयाम्। ब्रह्मचर्य दृढतादिभिर्यमैः आप्लवादिनियमैश्च पापिताः कुर्महे दृढममी सुखासनम् पङ्कजाध्यमपि वा भवत्पराः। तारमन्तरनुचिन्त्य सन्ततम् प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत्य आस्महे भवदुपासनोन्मुखाः। अस्फुटे वपुषिते प्रयत्नतो धारये मधिषणाम् मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः। विस्फुटावयवभेदसुन्दरम् त्वद्वपुःसुचिरशीलनावशात् अश्रमम् मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः। ध्यायताम् सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताहृतात्मनाम् सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयितेव भासते। तत्समास्वदनरूपिणीम् स्थितिम् त्वत्समाधिमयि विश्वनायक आश्रिता पुनरतः परिच्युतौ आरभे मयि च धारणादिकम्। इत्थमभ्यसन निर्भरोल्लसत्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताम् गताः सञ्चरेम शुकनारदादिवत्। त्वत्समाधिविजये तु यः पुनः मङ्क्षुमोक्षरसिकक्रमेण वा योगवश्यमनिलम् षडाश्रयैः उन्नयत्यज सुषुम्नयाशनैः लिङ्गदेहमपि सन्त्यजन्नतो दीयते त्वयि परे निराग्रहः। ऊर्ध्वलोककुतुकी तु मूर्धतः साधमेव करणै निरीयते। अग्निवासरवलर्क्षपक्षगैः उत्तरायणजुषा च दैवतैः प्रापितोरविपदम् भवत्परो मोदवान् ध्रुवपदान्तमीयते। आसितोऽथ महरालये यदा शेषभक्तदहनोष्मणाध्यते ईयते भवदुपाश्रयस्तदा वेदसः पदमतः पुरैव वा तत्र वा तव पदे तवावसन् प्राकृतप्रलय एति मुक्तताम्। स्वेच्छया खलु पुरापि मुच्यते संविभिद्य जगदण्डमोजसा तस्य च क्षितिपयो महो निरद्यो महत्प्रकृतिसप्तकावृतिः। तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतम् विभो अर्चिरारिगतिमीदृशीम् व्रजन् विच्युतिम् न भजते जगत्पते। सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम्। गोपिका जीवनस्मरणम् गोविन्दा गोविन्दा।